निरोधदयः शान्तिः वनस्पतयः शान्ति विश्वे देवाः शान्ति ब्रह्म शान्ति गुं शान्तिः शान्तिरेव शान्तिः शान्तिरेधि गतो जनः समीहसे ततो न अभयं कुरु सन्नः कुरु प्रजाभ्यो भयान्नः पशुभ्यः हरिः ओम शान्ति शान्ति सर्वारिष्ट शान्तिर्भवतु। ओम स्वस्ति नो मितामस्तिना भगः स्वस्ति देव्यादितीरगणपदः स्वस्ति बन्धामनुचरीयमां सूर्या चन्द्रमसा पुनर्दर्शा जानता संगमे महि स्वस्ति न इन्द्रस्याग्निश्च स्वस्ति नो अरिकृति स्वस्ति ध्यावा पृथिवी सुचेतुला स्वस्ति वायु उपप्लवामहे सोम देवानो अदया स्वस्ति देवा अववान्तु विभवः स्वस्ति स्वस्ति संवादे शुभयन्नोस्तु अप्यान सिद्धावनुति पुनः बृहस्पतिः गया सुनिष्कया ताकस्त्वा सद्यो मराणा